श्रीमद् वाल्मीकि रामायणम् अरण्यकाण्डम् अष्टात्रिंशः सर्गः। मत्कृतोपसर्गम सहमानेन विश्वामित्रेण नीतेन रामेणाह सागरांबसि सुधुर प्रक्षिप्त इति रामप्रभाव वर्णयन् मारीचः सीतापहरणम् इहानुत्रापि महानर्तकरम अर्थकरम तस्ततो निवर्तस्वेति रावणं प्रार्थयते। कदाचिदप्यहं वीर्यात् पर्यटन् पृथिवीमिमां बलं नागसं सहंस्रस्य धारयन् पर्वतोपमः नीलजीमूतसङ्काशस्तप्तकाञ्चनकुण्डलः भयं लोकस्य जनयन् किरीटी परिघायुधः परिघायुधः व्यचरन् दण्डकारण्यं ऋषिमांसानि भक्षयन् विश्वामित्रोऽथ धर्मात्मा मद्भिरस्तो महामुनिः स्वयं गत्वा दशरथं नरेन्द्रं मिदमब्रवीत् अयं रक्षतु मां रामः पर्वकाले समाहितः मारीचान्मे भयं घोरं समुत्पन्नं नरेश्वर इत्येवमुक्तो धर्मात्मा राजा दशरथस्तदा प्रत्युवाच महाभागं विश्वामित्रं महामुनिम् ऊनद्वादशवर्षोऽयम् अमकृतास्त्रश्च राघवः कामं तु मम सैन्यं मया सह गमिष्यति बलेन चतुरङ्गेण स्वयमेत्य निशाचरं वदिष्यामि मुनिश्रेष्ठ शत्रुं तव यतेप्सितम् एवमुक्तः स तु मुनि राजानम् इदमब्रवीत् रामान्नान्यत् बलं लोके पर्याप्तं तस्य रक्षसः देवतानामपि भवान् समरेश्वभिपालकः आसीत् तव कृतं कर्म त्रिलोकविदितं नृप काममस्ति महत्सैन्यं तिष्ठत्वः परन्तप बालोऽप्येष महातेज समर्थस्य निग्रहे गमिष्ये राममादाय स्वस्ति तेऽस्तु परन्तप इत्येवमुक्त्वा स मुनि तमादाय नृपात्मजं जगाम परमप्रीतो विश्वामित्रः स्वमाश्रमं तं तथा दण्डकारण्ये यज्ञमुद्दिश्य दीक्षितं बभूवोपस्थितो रामश्रियं रामश्चित्रं विस्पारयन् धनुः अजातव्यञ्जन श्रीमान् बालश्याम शुभेक्षणः एकवस्त्रधरो धन्वी शिखी कनकमालया शोभयन् दण्डकारण्यं दीतेन स्वेन तेजसा अदृश्यत तदा रामो बालचन्द्र इवोदितः ततोऽहं मेघ सङ्काशस्तप्त काञ्चन कुण्डलः बलित दत्तवरो दर्पादा जगामाश्रमम् आश्रमान्तरम् तेन दृष्ट प्रविष्टोऽहं सहसैवोद्यतायुधः मां तु दृष्ट्वा धनुस्सज्जमस्त्रभ्रान्तचकारः अवजानन्न संयोगाद् भालोऽयमिति राघवं विश्वामित्रस्य तां वेदि वेदिमभ्यगदावं कृतत्वरः विश्वामित्रस्य तां वेदिम् अभ्यदावं कृतत्वरः तेन मुक्तस्ततो भानः क्षितशत्रुनिबर्हणः तेनाहं ताडितः क्षिप्तः समुद्रे शतयोजने नेच्छता तात मां हन्तुं तदा वीरेण रक्षितः रामस्य शरवेगेण निरस्तो भ्रान्तचेतनः पातितोऽहं तदा तेन गम्भीरे सागराम्बसि प्राप्य संज्ञां चिरात्तात लङ्कां प्रति गतः पुरीम् एवमस्ति तदा मुक्तः सहायास्ते निपातिताः
अकृतास्त्रेण रामेण बालिना क्लिष्टकर्मणा तन्मया वार्यमानस्तु यदि रामेण निग्रहं करिष्यस्यापदं घोरं क्षिप्रं प्राप्य न शिष्यति शिष्यसि क्रीडारतिविधिज्ञानं समाजोत् समाजोत्सवदर्शिनां रक्षसां चैव सन्तापम् अनर्थं च हरिष्यसि हर्म्यप्रासादसंवादां नानारत्नविभूषितां द्रक्ष्यसि त्वं पुरीं लङ्कां विनष्टां मैथिली कृते अकुर्वन्तोऽपि पापानि शुचयः पापसंश्रयान् परपापैर्विनश्यन्ति मत्स्यानागहते हदेयताम् दिव्यचंदन दिग्दांगान दिव्याभरणभूषितान द्रक्ष्यस्य विहतान भूमौ तव दोषात्तु राक्षसान हृतदारान सदा राश दशविद्रवतो दिशः हतशेषान शरणान् द्रक्ष्यसि त्वं निशाचरान् शरजालपरिक्षिप्ता अग्निज्वाला समावृतां प्रदग्ध भवनां लङ्कां द्रक्ष्यसि त्वं संशयः परदाराभिमर्शान् मर्शातु नान्यत् पापतरं महत् प्रमदानां सहस्राणि तव राजन् परिग्रहे भव स्वादरनिरतः स्वकुलं रक्ष राक्षसान् मानं वृद्धिं च राज्यं च जीवितं चेष्टमात्मनः कलत्राणि च सौम्यानि मित्रवर्गं तथैव च यदिच्छसि चिरं भोक्तुं मा कृता राम विप्रियं निवार्यमान सुहृदा मया भृशं प्रसह्य सीतां यदि दर्शयिष्यसि गमिष्यसि क्षीण बल सवास बान्धवो यमक्षयं राम शरस्तजीवितः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे अष्टात्रिंशः सर्गः।